पशोरविमन्यते अश्वशपेन द्वितीयामाहुतिन्दुहोऽन्यी अशभो वा एकशपम् रुद्रोऽग्निस्पृष्टकृत रुद्रादेव पशोरन्तरददाति अथो यत्रैजाहुतिर्भोजते तदर्थरुद्रः पशोरविमन्यते अयस्तमयेन गमण्डलनाम् तृतीया आहुतिर्जुहोत्यायास्तो वै प्रजाः रुद्रोऽग्निस्पृष्टकृत रुद्रादेव प्रजा अन्तर्ददाति अथो यत्रैषाहुतिर्भोजते तदर्थरुद्रः प्रजा अभिमन्यते अवश्यत्वा मनसा चेकिता तं तपसो जातं तपसो विधुमतम् इहं प्रजामिहरजगं प्रजातं प्रजायस्व प्रजया पुत्रकामा अपश्यत्वा मनसा दीप्या नागस्वाय आप्तनोरुं रुद्रिधेनाथवानात् उपमामुच्छाय व्रजद्भवोजा प्रजायस्व प्रजया पुत्रकामे इमान् त्वमिन्द्रवेत्वस्व पुत्रागं सुभगात्रुणो दशास्यां पुत्रानाथेहि त्रिमेकादशकृति विद्यावरुणासौ वनसवदत्तं राजस्पाशं प्रजपालेषु दत्तम् प्रजां पुष्टिं भोजमस्मासु दत्तत्तेभ्यः पाय प्रजयदत्नायोः पुनस्तादित्यारुद्धावतवस्वमिन्महान् पुरब्रह्माणो वसुरेतयक्षैः हृदयतत्त्वं ततो वर्धयस्व सत्या सत्तुयजमानस्य कामाः सत्या सत्तुरत्तसत्या सत्या सत्तुयजमानस्य यजमानस्य सत्तुसत्या सत्या सत्तुयजमानस्य सत्तुयजमानस्य यजमानस्य सत्तुरत्तुयजमानस्य कामाः यजमानस्य सत्तुरत्तुयजमानस्य कामाः यजमानस्य कामाः कामाः यजमानस्य यजमानस्य कामायति कामाः शतमानं भवति शतायुः पुरुषस्कृतेन्द्रियायुष्येवेन्द्रिये प्रतिष्ठति सुमङ्गले यं मधुरिमागं समेत पश्यताम् ध्यातास्तं विपरेतन येन योः वधूवरयोः अविच्छिन्ना प्रीतिरस्तु पुत्रपौत्रधनधान्याभिवृद्धिरस्तु అందరూ వేసి తెచ్చుకోండి గురు ప్రార్థన